नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। अखंडम सच्चिदानंदम वंदेहम योखिलम जगत चरीकर्ति बरी भर्ति संजरी हर्ति लीलया वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोस्मि मुनित्रयम् जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रुत्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे नमः। सर्वेभ्यः अत्र समेषां हार्दं स्वागतं व्याहरामः। ध्वनिः सम्यक् अस्ति? आं महोदय सम्यक् अस्ति। तर्हि अत्र कश्चित् प्रश्नः अस्ति। कः प्रश्नः? तर्हि अस्माभिः आदौ एव पठितं यद् धातुवाच्या या क्रिया भवति सा असत्त्वभूता भवति। तत् फलं वा भवेत् व्यापारो वा भवेत्। धातुवाच्यं फलमपि असत्त्वभूतं भवति, पुनः धातुवाच्यः व्यापारः अपि असत्त्वभूतः भवति इति अस्माभिः आरम्भे एव पठितमस्ति। असत्त्वभूतो भावश्च तिङ्पदैः अभिधीयते। अत्र तत्र तिङ्पदैः इत्यस्य अर्थः तिङ् प्रकृतिभिः धातुभिः इत्यर्थः इति अस्माभिः पठितम्। तदा अत्र कस्यचित् प्रश्नः अस्ति। ननु असत्त्वभूतक्रियायाः धात्वर्थत्वे पाकः इत्यत्रापि तत्प्रत्ययापत्तिः। यदि धातुवाच्या क्रिया असत्त्वभूता अस्ति तर्हि पाकः इत्यत्रापि पचिः धातुः विद्यते। अतः अत्रापि असत्त्वभूतायाः क्रियायाः प्रतीतिः स्यात्। तत्र यदि भवन्तः वदन्ति इष्टापत्तिः असत्त्वभूतायाः क्रियायाः प्रतीतिः भवतु, इष्टमेव अस्ति, तदा वदति यदि इष्टापत्तिः उच्यते चेत् भाष्य विरोधः अस्ति। भाष्यकारः वदति कृद अवहितो भावो द्रव्यवत् प्रकाशते। कृद इत्युक्ते यदि तदन्त विधिं कुर्मः तर्हि कृदन्तेन अवधीयमानः यः भावः अस्ति अर्थात क्रिया अस्ति सा क्रिया द्रव्यवत् प्रकाशते। द्रव्यवत् इत्युक्ते
सत्वरूपेण प्रकाशते। तर्हि कृदन्तवाच्यः यः भावः भवति, व्यापारः भवति, क्रिया वा भवति, सा तु सत्वरूपेण प्रकाशते इति भाष्यकृद्भिः उक्तम्। किन्तु प्रकृतग्रन्थानुसारं तु तत्र असत्वभूते असत्वरूपेण प्रतीतिः स्यात्, भाष्यानुसारं सत्वरूपेण प्रतीतिः स्यात्, अतः विरोधः अस्ति इति प्रश्नः अस्ति। अस्य प्रश्नस्य उत्तरम् इदमस्ति। पाकः इत्यत्र भागद्वयमस्ति। पच इति प्रकृतिभागः, घञ् इति प्रत्ययभागः। तत्र प्रकृत्या असत्वभूतायाः क्रियायाः प्रतीतिः भवति, प्रत्ययेन च सत्वभूतायाः क्रियायाः प्रतीतिः भवति। अत्र कृत अभिहितः इत्यनेन कृत इत्यनेन कृत प्रत्ययस्यैव ग्रहणं कर्तव्यं, कृदन्तस्य ग्रहणं न कर्तव्यम्। तस्मात् कृत प्रत्ययेन अविधीयमानः यः भावः भवति सः द्रव्यवत् प्रकाशते, तद् सर्वैः अंगीक्रियते। किन्तु प्रकृत्या धातुना यः भावः प्रतिभाति स तु असत्वरूपेणैव प्रतिभाति। तस्मात् भाष्येण साकं कोऽपि विरोधः नास्ति। अस्यैव प्रश्नस्य उत्तरम् आचार्यः ददाति। एकं भिन्नं दृष्टान्तं प्रदाय अस्य प्रश्नस्य उत्तरं ददाति। कारिका अस्ति आख्यात शब्दे भागाभ्यां साध्य साधन रूपता प्रकल्पिता यथा शास्त्रे सा घयादिस्वपि क्रमः। आख्यात शब्दे इत्युक्ते पश्य मृगो धावति इत्यादौ भागाभ्यां तिगंताभ्याम इति। पश्यन्तु, पश्य मृगो धावति इति वाक्यमस्ति। किं वाक्यमस्ति? पश्य मृगो धावति। पश्य मृगो धावति। तर्हि अथवा एकमपरं वाक्यं पश्यामः, पचति भवति इति वाक्यमस्ति। अत्र पचति इदमपि तिगन्तं पदमस्ति, भवति इति इत्यपि तिगन्तं पदमस्ति। तर्हि पचति इत्यनेन या क्रिया उच्यते सा साधन रूपा अस्ति, भवति इत्यनेन या क्रिया उच्यते सा साध्य रूपा अस्ति। तस्मात् पाककर्तृका सत्ता इति बोधः पचति भवति इत्यस्मात् भवति। अतः यद्यपि तिगन्तं पदं क्रियायाः उपस्थापकं भवति, क्रिया च साध्यभूता भवति इति अस्माभिः उक्तं, किन्तु धातुना उपस्थाप्या या क्रिया सा साध्यभूता भवति इति अस्माभिः उक्तम् आसीत्। किन्तु धातुवाच्या क्रिया साधनभूता अपि भवितुम् अर्हति। यथा पचति भवति इत्यत्र पचति इत्यत्र या पचिः धातुः तेन उपस्थाप्या या क्रिया सा साधनभूता क्रिया अस्ति, भवति इत्यनेन उपस्थाप्या या क्रिया सा साध्यभूता अस्ति। द्वयोः क्रिययोः मध्ये एव अत्र क्रियाकारक भाव संबंधः अस्ति, साध्य साधन भाव संबंधः अस्ति। अतः तिगंत पदाभ्याम उपस्थितयोः
क्रिययोः मध्ये यथा साध्य साधन भावः भवितुमर्हति, क्रिया एव साधनं भवितुमर्हति, क्रिया एव साध्या भवितुमर्हति, तथैव पाकः इत्यत्रापि प्रकृत्या असत्वभूता क्रिया उच्यते, प्रत्ययेन च सत्वभूता क्रिया उच्यते। अतः अत्र पाकः इत्यत्र असत्वभूतायाः क्रियायाः अपि प्रतीतिः भवति, सत्वभूतायाः क्रियायाः अपि प्रतीतिः भवति। तस्मात् एक सत्वभूताया एव क्रिया वा भविष्यति, असत्वभूता एव क्रिया वा भविष्यति इति किमपि प्रतिबंधकं नास्ति। द्विविधायाः अपि क्रियायाः अत्र प्रतीतिः भवति। तदेव अत्र पश्य मृगो धावति इति वाक्यमस्ति। अत्र धावति इत्यनेन उपस्थाप्या या क्रिया सा साधनभूता क्रिया अस्ति। पश्य इत्यनेन उपस्थाप्या या क्रिया सा साध्यभूता अस्ति। साधनम एव किमुच्यते? सत्वम इति उच्यते। साध्यम एव असत्वम इति उच्यते। तस्मात् तिगन्तेन उपस्थाप्या क्रिया अपि साधनं भवितुमर्हति, साध्यं च भवितुमर्हति। तथैव पाकः इत्यादौ प्रकृत्या उपस्थाप्या या क्रिया सा साध्यभूता अस्ति, सा असत्वरूपा अस्ति। प्रत्ययेन उपस्थाप्या या क्रिया सा साधनभूता अस्ति, सत्वरूपा च अस्ति। अतः अत्र असत्वभूतायाः क्रियायाः अपि प्रतीतिः भवति, सत्वभूतायाः क्रियायाः अपि प्रतीतिः भवति। तस्मात् कृद अविहितो भावः द्रव्यवत् प्रकाशते इति भाष्येण सह कोऽपि विरोधः नास्ति। आख्यात शब्दे पश्य मृगो धावति इत्यादौ भागाभ्याम इत्युक्ते तिगंताभ्याम क्रियायाः साध्य साधन रूपता स्वीकृता अस्ति, प्रकल्पिता अस्ति। यथा शास्त्रे प्रकल्पिता अस्ति सा व्यवस्था घयादिष्वपि वर्तते। अत्रापि प्रकृत्या असत्वभूता क्रिया इत्युक्ते साध्यभूता क्रिया, प्रत्ययेन च साधनभूता क्रिया इत्युक्ते सत्वभूता क्रिया प्रतिभाति। तस्मात् अत्र यथा क्रियायाः वाचकद्वयमस्ति सैकतः आं महोदय। पश्य मृगो धावति इत्यत्र क्रियायाः वाचकद्वयमस्ति न वा? आम् अस्ति। तर्हि एकं धावति पदं साधनभूतां क्रियां वदति, पुनः पश्य पदं साध्यभूतां क्रियां वदति। आम्। तथैव पाकः इत्यत्रापि क्रियायाः वाचकद्वयमस्ति। प्रकृतिः अपि क्रियावाचिका अस्ति, प्रत्ययोपि क्रियावाचकः अस्ति। तत्र प्रकृतिः साध्यभूताम् असत्वभूतां क्रियां वदति, प्रत्ययः साधनभूतां सत्वभूतां क्रियां वदति। तस्मात् उभयोः अपि प्रतीतिः भवति। असत्वभूतायाः क्रियायाः अपि प्रतीतिः भवति, सत्वभूतायाः क्रियायाः अपि प्रतीतिः भवति। यतोहि अत्र यथा क्रियावाचकं पदद्वयमस्ति तथैव अत्रापि क्रियायाः वाचकद्वयमस्ति, प्रकृतिः प्रत्ययश्च। अतः उभयोः प्रतीतिः पाकः त्यागः इत्यादौ भवति। ज्ञातम्? आम्। आख्यात शब्दे पश्य मृगो धावति इत्यादौ भागाभ्याम इत्युक्ते तिगंताभ्याम साध्य साधन रूपता प्रकल्पिता अस्ति। अत्र भागाभ्याम इत्यस्य अर्थः प्रकृति प्रत्यय भागाभ्याम इति अर्थः कैश्चित् कृतः, सः अर्थः अत्र न ग्राह्यः।
यतोहि अत्रापि प्रकृति प्रत्यय भागाभ्यां क्रिया नोच्यते, अत्रापि प्रकृति प्रत्यय भागाभ्यां क्रिया नोच्यते। तस्मात् भागाभ्याम इत्यस्य तिगंताभ्याम इत्येव अर्थः वक्तव्यः, प्रकृति प्रत्यय भागाभ्याम इति अर्थः न वक्तव्यः। अन्यथा इदम उदाहरणम् एव न स्यात्। धावति इत्येव उदाहरणं प्रयच्छन्तु। धावति अत्र प्रकृति प्रत्यय भागः अस्ति न वा? अस्ति। तस्मात् भागाभ्याम इत्यस्य तिगंताभ्याम इत्येव अर्थः वक्तव्यः। प्रकृति प्रत्यय भागाभ्याम इति अर्थः न वक्तव्यः। साध्य विवरणकारोक्तं न वा? विवरणकारः कः इति अहं न स्मरामि। टीकादौ यदि कुत्रचित् पश्यामः चेत् ज्ञातुं शक्यते। विवरणकारः कः भवितुमर्हति? अन्वेषणं कुर्वन्तु कः अस्ति। महोदय दर्शनशास्त्रे तु प्रकाशजति एक न तेन ते अत्र तेषां सम्बन्धः नास्ति। वाक्यपदीये यदि एवं स्यात् अथवा विवरणपदेन तत्र काशिकादौ भवितुम् अर्हति। काशिका इत्युक्ते न्यासे अथवा पदमञ्जर्यां वा प्रसंगात् एवं कश्चित् विचारः आगतः स्यात्, अतः ते विवरणकाराः भवितुम् अर्हन्ति। तदेकवारं द्रष्टव्यम्। तस्मात् साध्य साधन रूपता यथा क्रमं ग्राह्या इत्युक्ते धापति पदं साधनभूतां क्रियां वदति, पश्य पदं साध्यभूतां क्रियां वदति। वदति न वा? आं वदति। महोदय साधनभूतं नाम अत्र किं कारकं साधनम् इति? तदेव भो कारकं धावनम् एव कर्म अस्ति न वा? आमामाम्। साधनं नाम कारकम्। कारकम्। अत्र कारकं क्रिया एव अस्ति। तस्मात् सामान्येन अस्माभिः किं दृष्टमस्ति? द्रव्य क्रिययोः मध्ये साध्य साधन भावः भवति न वा? आं भवति। रामः गच्छति, पुस्तकं पठति, तस्मात् अस्माभिः एवं दृष्टमस्ति यद् द्रव्यं साधनं भवति, क्रिया साध्या भवति। तस्मात् द्रव्य क्रिययोः मध्ये साध्य साधन भावः अस्माभिः दृष्टः अस्ति। दृष्टः अस्ति न वा? आमां दृष्टः। क्रिययोः मध्ये एव साध्य साधन भावः अस्माभिः सामान्येन न दृष्टः, किन्तु भवति। क्रिया एव साधनमपि भवितुमर्हति, साध्यमपि भवितुमर्हति। भवति न वा? आं भवति। तस्मात् साधनम् एव सत्वम् इति उच्यते, साध्यम् एव असत्वम् इति उच्यते। आदौ एव प्रोक्तं न वा? कुत्र? असत्त्वभूतभावश्च तिङ्पदिरविधीयते तत्र वा? आमाम्। इदमेव असत्वभूत तदेव असत्वभूतत्वम् इति प्रोक्तं न वा? आमामाम्। तस्मात् सामान्येन एवम् अस्ति, साधनं सत्वं भवति, साध्यम् असत्वं भवति। तस्मात् तिगन्ते अपि क्रिया साधनं भवति, साध्यञ्च भवति। तिगन्तवाच्या क्रिया साधनमपि भवितुमर्हति, साध्यमपि भवितुमर्हति। तर्हि तेन वाक्येन सह अस्य विरोधः नास्ति वा? न वा? तत्र उक्तं तिङ्पदिरविधीयते, असत्त्वभूतभावश्च तिङ्पदिरविधीयते। विरोधः नास्ति। तेन वाक्येन साकं विरोधः नास्ति। कुतः? यद्यपि यत्र धावति पदेन उपस्थाप्य क्रिया साधनभूता अस्ति, किन्तु तत्र लिंग संख्यायाः अन्वयस्तु न संभवति। धातु वाच्याया क्रिया भवति, सा साधनं भवितुम् अर्हति, किन्तु तत्र लिंगस्य संख्यायाश्च अन्वयः न भवति। तस्मात् सा असत्वभूता अपि अस्ति। अतः असत्वभूतो भावश्च तिङ्पदैः अविधीयते इत्यनेन साकं तस्य विरोधः नास्ति।
किंच क्रियान्तर आकांक्षा अनुत्थापकवच्छेदकत्वं पश्चित् तत्र नास्ति। यदि धावत् इत्यस्य क्रियात्वं स्यात्। किं किं वक्तुम् इच्छति? पश्य इति यदस्ति तस्य क्रियान्तर आकांक्षा विद्यते खलु। नो धावति इति क्रियायाः आकांक्षा विद्यते। न, वस्तुतः अत्र क्रियायाः आकांक्षा नास्त्येव। पश्य मृगो धावति इति वाक्यम् उक्तमस्ति, अत्र क्रियायाः आकांक्षा स्वभावेन नास्ति। मृगः धावति इति भवान् वदति चेत् दर्शनस्य आकांक्षा भवति वा? न भवति। अतः क्रियान्तरस्य आकांक्षा नास्ति। तथापि इदं वाक्यं प्रोक्तमस्ति, अत्र क्रियायाः एव साधनत्वं विवक्षितम् अस्ति, क्रियायाः एव कर्मत्वं विवक्षितम् अस्ति। न अहं वदामि यत् क्रियान्तर आकांक्षा अनुत्थापकवच्छेदकत्वं साध्यत्वम् इति लक्षणापेक्षया तत्र लिङ्गानन्वयित्वं साध्यत्वम् इति लक्षणम् अधिकं युज्यते अत्र। उभयम् अपि अत्र युज्यते। अत्र क्रियान्तरस्यापि आकांक्षा नास्ति। एका आकांक्षा भवति उत्थिताकांक्षा, एका आकांक्षा भवति उत्थाप्याकांक्षा। यदि भवान् मृगः धावति इति वदति चेत् क्रियान्तरस्य आकांक्षा नैव जायते। एवम्। अतः अत्र धावति पदोपस्थाप्या या क्रिया, तस्यां क्रियायां क्रियान्तराकांक्षा नुत्थापकता वच्छेदक रूपवत्वं साध्यत्वमपि अस्ति, पुनः लिंग संख्या अनन्वयित्व रूपं साध्यत्वमपि अस्ति। ज्ञातम्? आमां। तर्हि वस्तुतः अनेन उपस्थाप्या क्रिया सा साध्यभूता एव अस्ति, असत्त्वभूता एव अस्ति। किंतु दर्शने सा कर्मत्वेन अन्वयः भवति। दर्शने कर्मत्वेन तस्य अन्वयः भवति। कथं? भवतां किमपि आश्चर्यमस्ति वा? नास्ति। दर्शन धावन कर्मकं दर्शनम् इति बोधः आमाम्। अस्ति। मया अवगतम्। पचति भवति इत्यस्य पाककर्त्रिका सत्ता। तर्हि भूधातु वाच्यायां क्रियायां पच धातु वाच्यायाः क्रियायाः साधनत्वेन अन्वयः भवति। आम्। ज्ञातम्? आमां। किंतु पचति भवति इत्यत्र पच धातु उपस्थाप्या या क्रिया सा असत्त्वभूता एव अस्ति, साध्यभूता एव अस्ति। तथापि तिङ्पदेन तस्य बोधः भवति, अभिधीयते। तिङ्पदेनैव अभिधीयते। हाँ, तथापि तर्हि साधनं किमर्थम् उक्तम्? यदि पचति भवति इत्यत्र पचति पदोपस्थाप्या या क्रिया सा असत्त्वभूता एव अस्ति, साध्यभूता एव अस्ति, तर्हि साधनमिति किमर्थम् उच्यते? तर्हि अपरस्यां क्रियायां कर्तृत्वेन अन्वयः भवति, तस्मात् साधनमपि उच्यते। किंतु वस्तुतः सा असत्त्वभूता एव अस्ति। कथं भूता अस्ति? असत्त्वभूता एव अस्ति। किंतु अत्र ग्रंथकर्तुः अभिप्रायः कः अस्ति? यत् पचति भवति, पश्य मृगो धावति इत्यादौ यथा धातुपस्थाप्या एव क्रिया साधनं भवति, धातुपस्थाप्या एव क्रिया साध्या भवति इति अस्माभिः दृष्टं न वा? दृष्टम्। तथैव पाकः इत्यत्रापि वाचकं द्वयम् अस्ति, प्रकृतिः प्रत्ययश्च। यथा पचति भवति इत्यत्र क्रियायाः वाचकद्वयम् अस्ति न वा? आम् अस्ति। एकं पचति अपरं भवति। तथैव पाकः इत्यत्रापि क्रियायाः वाचकद्वयं पच अथ च घञ्। तत्र पच पदोपस्थाप्या या क्रिया सा साध्यभूता, क्रिया। घञ् पदोपस्थाप्या या क्रिया सा साधनभूता, सत्त्वभूता, सिद्धा क्रिया। ज्ञातं न वा? आम्। इत्युक्ते अत्र यथा क्रियाद्वयं प्रतिभाति तथैव अत्रापि क्रियाद्वयम् अस्ति। तस्मात् कृद अभिहितः भावः द्रव्यवत् प्रकाशते इति भाष्यस्यापि विरोधः न भवति।
यतो हि अत्र घञ् प्रत्ययेन यस्याः क्रियायाः प्रतीतिः भवति सा द्रव्य रूपा एव अस्ति, अतएव तत्र लिंगस्य संख्यायाश्च अन्वयः अस्ति। किंच अत्र असत्वभूता अपि क्रिया प्रतिभाति, स तु प्रकृति भागेन प्रतिभाति। अतः असत्वभूता अपि क्रिया अत्र विद्यते, सत्वभूता क्रिया अपि अत्र विद्यते। ज्ञातम्? ज्ञातम्। तर्हि महोदय लिङ्गसङ्ख्यायाः अन्वयः प्रकृतिवाच्य क्रियानुरोधेन अथवा प्रत्ययवाच्य क्रियानुरोधेन? प्रत्ययवाच्य क्रियानुरोधेन। तत्र नियामकं किमपि अस्ति वा? नियामकम् इदमेव यत् प्रकृत्या तादृशी क्रिया नैव उच्यते। तादृशी क्रिया नाम प्रकृतिः सर्वदा असत्वभूतां क्रियाम् एव वदति, अतः तत्र लिंगस्य संख्यायाः अन्वयः नैव भवितुमर्हति। अतः प्रत्ययवाच्य क्रियायामेव लिंगस्य संख्यायाः वा अन्वयः कर्तव्यः। ज्ञातम्? साध्यत्वं क्रियान्तराकांक्षा नुत्थापकता वच्छेदक रूपवत्वम् इदम् उक्तमस्ति। साधनत्वं किं? साधनत्वं नाम कारकत्वेन अन्वयित्वं, कारकत्वेन अन्वयित्वं साधनत्वं। तस्मात् पश्यतु, धावति पदोपस्थाप्या या क्रिया अस्ति तत्र साध्यत्वम् अपि अस्ति, पुनः साधनत्वम् अपि अस्ति। साध्यत्वं कुतः अस्ति? यतो हि क्रियान्तरस्य आकांक्षा अत्र नैव अस्ति। क्रियान्तरस्य आकांक्षा अत्र नैव अस्ति। हाँ, किंतु दर्शने साधनत्वेन अन्वयः अस्ति, अतः अत्र साधनत्वम् अपि अस्ति। अतः अत्र धावति पदोपस्थाप्यायां क्रियायां साध्यत्वं तु अस्त्येव, किंतु साधनत्वम् अपि अस्ति। अत्र पश्य पदोपस्थाप्यायां क्रियायां तु साध्यत्वमेव अस्ति, साधनत्वं नास्ति। एवं च द्वाभ्यां तिगंताभ्याम उपस्थिता या क्रिया अस्ति तत्र एका साधनभूता अस्ति, अपरा च साध्यभूता अस्ति। तथैव अत्र प्रकृति प्रत्यय भागाभ्याम उपस्थिता या क्रिया भवति, तत्र प्रकृत्या उपस्थापिता क्रिया साध्यभूता अस्ति, प्रत्ययेन उपस्थाप्या या क्रिया सा सिद्धभूता अस्ति। अतः उभयथापि प्रतीतिः भवति, अतः भाष्यस्य विरोधः नास्ति। तदेव अग्रे वदति। सा घयादिस्वपीति प्रकृत्या साध्यावस्था, प्रत्ययेन साधनावस्था। इयान परम विशेषः घयाद्युपस्थाप्य लिंग संख्यान्वयिनी कारकान्वयिनी च आख्यांतोपात्ता तु नैवम्, तथापि कारकत्वेन अन्वयित्वमात्रेण दृष्टान्त दार्ष्टान्तिकता इति अवधेयम्। पश्यन्तु, सैकतः आं महोदय। पश्य मृगो धावति इत्यत्र धातुः एव साधनभूतां क्रियां वदति न वा? आं वदति। पाकः इत्यत्र घञ् प्रत्ययः अपि साधनभूतां क्रियां वदति। आं पाकः भवति, अत्र भवनक्रियायाः कर्ता क्रिया एव विद्यते, घञ् पदोपस्थाप्या क्रिया। तर्हि धातुः अपि साधनभूतां क्रियां वदति, प्रत्ययोऽपि साधनभूतां क्रियां वदति। तर्हि अनयोः मध्ये कः भेदः? तर्हि एकः भेदः अस्ति, प्रत्ययेन उपस्थाप्या या क्रिया तत्र लिंग संख्यादीनाम् अन्वयः भवितुम् अर्हति, पुनः तस्याः अपरत्र कारकत्वेन अन्वयः भवितुम् अर्हति। किन्तु आख्यातेन तिगंतेन उपस्थाप्या या क्रिया भवति तत्र लिंग संख्यादीनाम् अन्वयः भवितुम् नार्हति। अयमेव भेदः अस्ति। किंतु
धातु उपस्थाप्य क्रिया अपि साधनं भवितुं तु अर्हति। ज्ञातम्? आम् महोदय। तर्हि यत्र कश्चित् वक्तुं शक्नोति तर्हि अयम् अयं दृष्टान्तः अस्ति, पश्य मृगो धावति, अयं दार्ष्टान्तः अस्ति। तर्हि दृष्टान्त दार्ष्टान्तयोः मध्ये भेदः अस्ति। अत्र तु प्रत्ययेन उपस्थाप्य या क्रिया सा लिंग संख्यान्वयिनी अस्ति, किन्तु अत्र या साधनभूता क्रिया अस्ति सा लिंग संख्यान्वयिनी नास्ति। अतः दृष्टान्त दार्ष्टान्तयोः मध्ये भेदः अस्ति। तर्हि अवश्यं भेदः अस्ति, किन्तु एकत्र साम्यम् अस्ति। सर्वथा साम्यं दृष्टान्त दार्ष्टान्तयोः मध्ये न भवति। कुतः? कस्मिंश्चित् अंशे एव साम्यं भवति। अत्र यथा प्रत्ययेन उपस्थाप्य क्रिया साधनम् अस्ति, अत्र प्रकृत्या उपस्थाप्य क्रिया साधनम् अस्ति। अतः क्रिया साधनं भवितुम् अर्हति इत्यत्रैव दृष्टान्त दार्ष्टान्तिकता विद्यते। कारकत्वेन अन्वयित्वमात्रेण दृष्टान्त दार्ष्टान्तिकता इति अवधेयम्। तस्मात् अयम् अभिप्रायः यत् अत्र क्रियायाः वाचकद्वयम् अस्ति। प्रकृतिः साध्यभूताम् असत्त्वभूतां क्रियां वदति, प्रत्ययः साधनभूतां सत्त्वभूतां क्रियां वदति। अतः भाष्यस्यापि विरोधः नास्ति, पुनः असत्त्वभूतायाः क्रियायाः अपि प्रतीतिः भवति, तत्रापि समस्या नास्ति। ज्ञातम्? आम् महोदय। अधुना कश्चित् वदति, पश्यतु, यदि पाकः इत्यत्र क्रियायाः वाचकद्वयम् अस्ति चेत् तत्र द्वयोः क्रिययोः प्रतीतिः भवति वा? न भवति महोदय। पाकः इत्यनेन विक्लित्य अनुकूल व्यापारः इति सकृदेव प्रतीतिः भवति न वा? आम् महोदय। तर्हि कथं भवद्भिः उच्यते प्रकृत्या साध्यभूता क्रिया तत्र प्रतिभाति, प्रत्ययेन साधनभूता क्रिया प्रतिभाति इति कथम् उच्यते? तर्हि यद्यपि यदा अर्थः एकः एव भवति तदा वारद्वयं तु तस्य प्रतीतिः न जायते, किन्तु अत्र प्रकृत्युपस्थाप्य क्रिया अपि प्रतिभाति इति अस्माभिः अवश्यम् अङ्गीकर्तव्यम्। कुतः? पश्यन्तु, ओदनस्य पाकः इति प्रयोगः भवति न वा श्रीवास महोदय? आम् भवति महोदय। ओदनस्य पाकः इत्यत्र यथा तण्डुलस्य पाचकः इति प्रयोगः भवति, तथैव ओदनस्य पाकः इति प्रयोगः अस्ति। ओदनस्य पाकः इत्यत्र कर्तृकर्मणोः कृति इत्यनेन कर्मणि षष्ठी अस्ति। कर्मकारकस्य धातुपस्थाप्यायां क्रियायामेव अन्वयः भवति। समेषां कारकाणां कुत्र अन्वयः भवति? क्रियायां। क्रियायां, तत्रापि धातुवाच्यायामेव क्रियायां। प्रत्ययवाच्यायां क्रियायाम् अन्वयः नैव भवति। तस्मात् ओदनस्य पाकः इत्यत्र ओदनस्य धातुवाच्य क्रियायामेव अन्वयः भविष्यति। तेन ओदनवृत्ति विक्लित्त्यनुकूल व्यापारः इति ओदनस्य पाकः इत्यस्य अर्थः अस्ति। अतः अत्र अयं प्रयोगः एव प्रमाणम् अस्ति यत् घयन्तेपि धातुना क्रिया प्रतिभाति। धातुवाच्य क्रियायामेव कारकाणाम् अन्वयः इति कथमुच्यते? किं प्रमाणम्? किं प्रमाणम् इत्युक्ते कारकाणां धातुवाच्य क्रियायामेव अन्वयः भवति, अन्यत्र कुत्रापि अन्यथा हिरुक् क्रियामात्रे अन्वयः उच्यते। अन्यथा हिरुक् इत्यादि अव्ययेन उपस्थाप्यायां क्रियायाम् अपि कारकाणाम् अन्वयः भवेत्, किन्तु तथा न भवति। अतः
कारकाणां तु धातुवाच्य क्रियायाम् एव अन्वयः इति सिद्धान्तः। एवम् अस्तु। असत्वभूतायाम् एव क्रियायां कारकाणाम् अन्वयः भवति। साध्यभूत यतो हि साधनम् अस्ति, साधनं साध्यांशे एव अन्वेति। ओदनस्य पाकः इति कर्मषष्ठ्याः मानत्वात् न च घयन्ते धातुना तथा विधाने मानाभावः। ओदनस्य पाकः इति कर्मषष्ठ्याः मानत्वात्। तर्हि कश्चित् वदति अत्र ओदनस्य पाकः अस्ति, अस्ति क्रियायाः अध्याहारः अस्ति न वा? अस्ति महोदय। अतः तत्र अध्याहृत क्रियाम् आदाय अत्र षष्ठी अस्ति, न तु अत्र अन्वयात् षष्ठी। तर्हि इति न वक्तव्यम्। कर्तृकर्मणोः कृति इत्यनेन कृदन्त योगे एव षष्ठी भवति, तिङन्त योगे षष्ठी न भवति। तिङन्त योगे तु नलोकाभ्य निष्ठा खलर्थ त्रीणाम् इत्यनेन षष्ठ्याः निषेधः भवति। तस्मात् अत्र ओदनस्य धात्वर्थे अन्वयः कार्यः अस्ति। अतः अयं प्रयोगः एव प्रमाणम् अस्ति यत् घयन्तेपि इत्युक्ते भावप्रत्ययान्तस्य यत्र प्रयोगः अस्ति तत्रापि धात्वर्थः प्रतिभाति। एवं रीत्या काष्ठैः पाकः इत्याद्यपि इष्टमेव। काष्ठैः ओदनस्य पाकः, चैत्रेण ओदनस्य पाकः, एवं भूताः प्रयोगाः भवन्त्येव। यथा तिङन्त प्रयोगे कारकाणि भवन्ति तथैव कृदन्त प्रयोगे अपि कारकाणि भवन्ति। तेषां कारकाणां प्रकृति वाच्यायां क्रियायाम् एव अन्वयः कार्यः। तस्मात् ओदनस्य पाकः इति प्रयोगः कथं भवेत्, काष्ठैः पाकः इति प्रयोगः कथं भवेत्, यतो हि अत्र तु प्रकृत्यर्थस्य प्रतीतिः न भवति इति संशयः नैव कार्यः। तत्र काष्ठैः पाकः इति एकमेव वाक्यं वा? तत्र क्रियते इति क्रियायाः अध्याहारः न कर्तव्यः वा? न भवति भवति इति काष्ठैः पाकः भवति इति अध्याहारः अस्ति। काष्ठैः पाकः भवति। अधुना काष्ठं करणम् अस्ति। आमां। कस्याः क्रियायाः करणम् अस्ति? तर्हि पाकक्रियायाः करणम् अस्ति। ज्ञातम्? अतः यस्याः क्रियायाः करणं तत्रैव अन्वयः कार्यः न वा? आमाम्। अतः अस्य पाके अन्वयः अस्ति। तत्र घञ् प्रत्ययवाच्ये पाके अन्वयः भवितुं नार्हति। तस्मात् धातुवाच्ये पाके एव अन्वयः कार्यः। ठीक है? हाँ। न च घयन्ते धातुना तथाभिधाने मानाभावः। तर्हि मानाभावः नास्ति, मानं विद्यते। किं मानम् अस्ति? ओदनस्य पाकः इत्यत्र ओदन पदात् या कर्मणि षष्ठी विद्यते सा षष्ठी एव प्रमाणम् अस्ति यद् पाकः इत्यत्र धातुना क्रिया प्रतिभाति। यदि यत्र धातुना साध्यभूतायाः क्रियायाः प्रतीतिः न स्यात् तदा ओदनस्य इत्यत्र कर्मणि षष्ठी नैव स्यात्। यतो हि कर्तृत्वं कर्मत्वं करणत्वम् इदं सर्वमपि साध्यभूतायाः क्रियायाः एव भवति। साधनभूतायाः इत्युक्ते सत्वभूतायाः क्रियायाः न भवति। न च अध्याहृत तिङन्त क्रियान्वयात् षष्ठी अत्र अस्ति इत्यस्य अध्याहारः कर्तव्यः अस्ति। अतः अस्ति क्रियाम् आदाय अत्र षष्ठी विद्यते तर्हि इति न वक्तव्यम्। कुतः? कर्तृकर्मणोः कृति इत्यनेन कृदन्त योगे एव तद्विधानात्। कृदन्त योगे एव षष्ठी भवति न तु तिङन्त योगे। तस्मात् अस्ति इत्यस्य अत्र अध्याहारः भवितुम् अर्हति, किन्तु अस्ति पदोपस्थाप्यां क्रियाम् आदाय अत्र षष्ठी नास्ति।
पाक इत्यत्र पाकपदम यदस्ति तस्य या प्रकृतिः अस्ति पच तदुपस्थाप्याम क्रियाम आदाय एव अत्र षष्ठी अस्ति। यतो हि कर्तृकर्मणोः कृति इत्यनेन कृदंत योगे एव षष्ठी विधीयते न तु तिगंत योगे। तिगंत योगे तु कर्मणि षष्ठी नैव भवति। कुतः न लोकाव्य निष्ठा खलर्थ त्रीणाम इति निषेधः अस्ति। अतएव तंडुलं पचति इत्यत्र षष्ठी भवति वा राहुलः? न भवति। कुतः? तत्र तिङ् प्रत्ययः अस्ति खलु। तिङ् प्रत्ययः अस्ति। न लोकाभ्य निष्ठ खलार्थ त्रीणाम् इत्यनेन निषेधः भवति न वा? ला इति अस्ति खलु। तदेव तदेव लादेश योगे इत्युक्ते तिगंत योगे षष्ठी न भवति। सत्री प्रत्ययान्तस्य प्रयोगः अस्ति चेत् षष्ठी न भवति। सानच् प्रत्ययान्तस्य प्रयोगः भवति चेत् लकारस्य स्थाने ये आदेशाः भवन्ति तेषां योगे षष्ठी नैव भवति। अतः अत्र यदि अस्ति क्रियायाः अध्याहारः कर्तव्यः अस्ति इत्यस्य तद्योगे यत्र षष्ठी अस्ति इति नैव वक्तव्यम्। पाकः इत्यस्य योगे एव अत्र षष्ठी अस्ति। तस्मात् अत्र प्रकृत्या साध्यभूतायाः क्रियायाः प्रतीतिः भवति इति अवश्यं स्वीकर्तव्यम्। एवं रीत्या काष्ठैः पाकः इत्याद्यपि इष्टमेव। अत्र काष्ठैः पाकः एवं भूताः प्रयोगाः अपि इष्टाः सन्ति। कुतः? यतो हि अत्र साध्यभूता क्रिया अस्ति। तस्यां कर्मणः अपि अन्वयः भवितुमर्हति, करणस्यापि अन्वयः भवितुमर्हति, कर्तुः अधिकरणस्य समेषां कारकाणाम् अन्वयः भवितुमर्हति। अतः यदि कश्चित् वदति काष्ठैः पाकः इति प्रयोगः न भविष्यति, यतो हि काष्ठैः इत्यत्र करणे तृतीया अस्ति, करणस्य तु साध्यभूतायाम् एव क्रियायाम् अन्वयः भविष्यति, पाकः इत्यत्र तु साध्यभूता क्रिया नैव विद्यते, अतः काष्ठैः पाकः इति प्रयोगः कथं तर्हि इति शंका न कर्तव्या। कुतः? पाकः इत्यत्र धातुना साध्यभूता क्रिया प्रतिभाति, तस्मात् तस्यामेव क्रियायां काष्ठादीनां करणानां ओदनादीनां कर्मणाम् अन्वयः भवितुमर्हति। तस्मात् काष्ठैः पाकः, काष्ठैः ओदनस्य पाकः, चैत्रेण काष्ठैः ओदनस्य पाकः एवं भूताः प्रयोगाः अवश्यं भवन्ति। पाकः इति किं सर्वदैव प्रथमपुरुष एकवचने भवति वा? तत्र किं वदति एकवारं पुनः वदतु भवान्। प्रथम पुरुषः अत्र कुत्र अस्ति भोः? नाम एकवचने किं भवति वा? एकवचने न भवति। पाकः वदतु, पाकौ, पाकाः, पाकं, पाकौ, पाकान्। ओदनस्य पाकं पश्यतु, शृणोतु, ओदनस्य पाकं पश्यतु। हाँ। द्वितीयान्ते द्वितीयायां प्रयोगः आगतः। आमां। तर्हि कथं भवतां नाम उदनस्य पाकः, काष्ठी पाकः, सर्वत्रैव पाकः पाक इति उच्यते। तस्मात् तर्हि भवान् अग्रे करोतु। केन निषेधः कृतः? ओदनस्य पाकं पश्यतु, ओदनस्य पाकं करोतु। पुनः अन्यासु अपि विभक्तिषु प्रयोगः अर्थानुसारं भविष्यति। अतः पाकः इत्यस्य तु सर्वासु विभक्तिषु सर्वेषु वचनेषु प्रयोगः भविष्यति। पाक घयन्तः शब्दः पुल्लिङ्गः भवति, अतः स्त्रीलिङ्गे प्रयोगः न स्यात्, नपुंसकलिङ्गे प्रयोगः न स्यात्। किन्तु पुल्लिङ्गे सर्वासु विभक्तिषु सर्वेषु वचनेषु अवश्यं प्रयोगः भवति। ज्ञातम्? अतः महोदय, तर्हि तत्र पाकं पश्यतु, पुनः तत्र क्रियायामपि तस्य अन्वयः भवति। तस्मिन् या क्रिया अस्ति तस्यां क्रियायां शृण्वन्तु राहुल महोदयः। ओदनस्य पाकं पश्यतु। अत्र ओदनस्य प्रकृतिवाच्यायां क्रियायाम् अन्वयः ज्ञातम्।
आमामाम् पुनः पश्यतु इत्यत्र दर्शने घञ् प्रत्ययवाच्य क्रियायाः कारकत्वेन अन्वयः। आम् स्पष्टम् ओदन कर्मक पाक कर्मक दर्शनम ज्ञातम्। आमाम् अतः पुनः तत् अन्यस्यां क्रियायां तत् कारकं भवितुमर्हति। आमाम् पचन्तं सिद्धत्वं साध्यत्वं साधनत्वम् उभयमपि आगतम्। हाँ न घञ् प्रत्यय वाच्यायां क्रियायां साध्यत्वं नैव अस्ति। साध्यत्वं नैव अस्ति। यतोहि न घञ् प्रत्ययवाच्य क्रियायां तु साध्यत्वं नास्ति। आम् हाँ तदेव गृहीतम्। ज्ञातम्। आमाम् अन्यस्य कस्यचित् सन्देहः अस्ति चेत् कृपया उच्यताम्। अस्तु एवमस्ति। तदेव अधुना एवं फलांशोऽपि धातुना असत्वावस्थापन्नः एव उच्यते। अतएव स्तोकं पचति इतिवत् स्तोकं पाकः इति उपपद्यते। सामान्येन आदौ व्यापारस्य लक्षणमुक्तं। किं लक्षणमुक्तं व्यापारस्य सैकतः? भावना विधा साध्यत्वेन विधीयमाना क्रिया इति उक्तमासीत्। तेन आदौ अस्माभिः इदं तु पठितं यद् व्यापारः साध्यभूता भवति। फलमपि साध्यभूतं भवति न वा, फलमपि असत्वभूतं भवति न वा इति मूले ग्रन्थकृद्भिः कुत्रापि नोक्तम्। अधुना प्रसंगात् तद् वदति। फलमपि असत्वभूतम् एव भवति। धातुवाच्यं फलमपि कीदृशं भवति? असत्वभूतम् एव भवति। ज्ञातम्? आम् एवं च फलांशोऽपि धातुना असत्वावस्थापन्नः एव उच्यते। अतएव स्तोकं पचति इति प्रयोगः न भवति न वा? आम् इतिवत् स्तोकं पाकः एवमपि प्रयोगः भवति। यतोहि अत्र यथा फले स्तोकस्य अन्वयः अस्ति, अतः कर्मत्वम् अस्ति, क्लीबत्वम् अस्ति, औत्सर्गिकम् एकवचनम् अस्ति। तथैव स्तोकं पाकः इत्यत्रापि धात्वर्थ फले एव स्तोकस्य अन्वयः अस्ति, अतः कर्मत्वम् अस्ति, क्लीबत्वम् अस्ति, औत्सर्गिकम् एकवचनं च अस्ति। स्तोकं पाकः इत्यपि उपपद्यते। ज्ञातम्? ज्ञातम्। तर्हि महोदय स्तोकं पाकः अस्य वाक्यस्य किं माने को अर्थः? स्तोकाभिन्न विक्लित्यनुकूल व्यापारः। आम् स्तोकं नाम मृदु मृदु स्वल्पं। हाँ स्वल्पम् एवं। स्तोकः पाकः एवमपि प्रयोगः भवति। स्तोकः पाकः एवमपि प्रयोगः भवति। तदा किं वक्तव्यं? स्तोक पदार्थः घञ् प्रत्ययवाच्य क्रियायां विशेषणम् अस्ति। तदा स्तोकः पाकः इति प्रयोगः। स्तोकं पाकः इति प्रयोगः अस्ति चेत् स्तोक पदार्थः धातुवाच्यायां विक्लिप्ति रूपायां क्रियायां विशेषणम् अस्ति। ज्ञातम्? घञ्वाच्य क्रियायाः विशेषणं चेत् तदानीं कः अर्थः भवति? तदानीं स्तोकाभिन्न पाकः। विक्लिप्तेः प्रतीतिः न भवति वा? किम्? तत्र विक्लिप्तेः प्रतीतिः न भवति वा? विक्लिप्तेः अपि स्तोकाभिन्नः विक्लिप्त्यनुकूल व्यापारः। अधुना अस्मिन् अर्थे अस्तु। नीलाभिन्नः घटः। नीलाभिन्नः घटः। पश्यतु, एकः प्रयोगः अस्ति विस्पष्टं पटुः। विस्पष्टं पटुः पटुः इति भाष्य प्रयोगः अस्ति। विस्पष्टं पटुः
अत्र विस्पष्टं कुत्र विशेषणमस्ति? पटु इत्यत्र वा? हा? पटु इत्यत्र विशेषणं क्रियते चेत् विस्पष्टः पटुः इति प्रयोगः विस्पष्टः। भवति। आमाम्। किन्तु विस्पष्टं पटुः इति प्रयोगः अस्ति। तर्हि महोदयः कृपया म्यूट् करोतु। गंगानाथ महोदयः कः अस्ति? हाँ, तर्हि विस्पष्टं पटुः इति प्रयोगः अस्ति। तत्र अर्थः अस्ति विस्पष्टं यद् पटुत्वं तद्वान्। अतः विस्पष्टं पटुः इति प्रयोगे विस्पष्टं पटुत्वे विशेषणम् अस्ति। कुत्र विशेषणम् अस्ति? पटुत्वे। पटुत्वे। तस्मात् तत्र क्लीबत्वम् अस्ति, विस्पष्टं पटुः। अतः तदा कः अर्थः कर्तव्यः? विस्पष्टं यत् पटुत्वं तद्वान् इति अर्थः कर्तव्यः। विस्पष्टः पटुः इति प्रयोगः क्रियते चेत् विस्पष्टाभिन्नः पटुः। तस्मात् पटोः विशेषणं तदा विस्पष्टः भवति, पटुत्वस्य विशेषणं चेत् विस्पष्टं भवति। तथैव घयः घयर्थस्य विशेषणम् अस्ति चेत् स्तोकः पाकः, धात्वर्थस्य विशेषणम् अस्ति चेत् स्तोकं पाकः। ज्ञातम्? आमाम्। एतदेव स्पष्टयति साध्यत्वेन क्रिया तत्र धातुरूप निबंधना सिद्धभावस्तु यस्तस्याः साघयादि निबंधनः। अधुना अत्र पाकः इत्यत्र साध्यभूता क्रिया अपि अस्ति, सिद्धभूता अपि क्रिया अस्ति। तत्र धातुवाच्या क्रिया साध्यभूता अस्ति, प्रत्ययवाच्या क्रिया सिद्धभूता अस्ति। ज्ञातम्? ज्ञातं न वा? आम् महोदय, ज्ञातम्। हाँ, सही कथः। राहुलः? आम् महोदय, ज्ञातम्। पश्यतु, ओदनस्य पाकः इति प्रयोगः क्रियते। कः प्रयोगः क्रियते? ओदनस्य पाकः। तर्हि पाकः इति पदं श्रुत्वा पाकपदार्थं च ज्ञात्वा क्रियान्तरस्य आकांक्षा भवतां जायमाना अस्ति न वा? जायमाना अस्ति। जायमाना अस्ति। तेन इदं प्रतिभाति यत् पाकः इत्यत्र काचित् क्रिया तथा अस्ति या सिद्धभूता अस्ति। यतोहि क्रियान्तरस्य आकांक्षा सिद्ध पदार्थः यदा भवति तदा एव क्रियान्तरस्य आकांक्षा भवति। भवति न वा? आमाम्। पुनः ओदनस्य पाकः, ओदनस्य इत्यत्र कर्मणि षष्ठी विद्यते, विद्यते न वा? आम्। कर्मणः तु साध्यभूतायामेव क्रियायाम् अन्वयः भविष्यति। आम्। तस्मात् पाकः इत्यत्र साध्यभूता अपि क्रिया क्रिया विद्यते। अस्ति। तस्मात् उभयविधा अपि क्रिया पाकः इत्यत्र विद्यते। तर्हि अत्र तु सामान्येन पाकः इदमेव वाचकम् अस्ति, तर्हि तेन कथं साध्यस्य सिद्धस्य च प्रतीतिः? तर्हि तथा संशयः। प्रत्ययभागाभ्याम्। अत्र भागद्वयमस्ति, प्रकृतिभागः प्रत्ययभागः। प्रकृतिभागः अपि वाचकः अस्ति, प्रत्ययभागः अपि वाचकः अस्ति। तत्र प्रकृतिः साध्यभूतायाः क्रियायाः वाचिका, प्रत्ययश्च सिद्धभूतायाः क्रियायाः वाचकः। तस्मात् क्रियान्तरस्य आकांक्षा अपि उपपन्ना भवति, पुनः ओदनादि कारकाणामपि अन्वयः सिद्ध्यति। ज्ञातम्? साध्यत्वेन क्रिया तत्र धातुरूप निबंधना सिद्धभावस्तु यस्तस्याः स घयादि निबंधनः। एवम् अस्ति। अधुना वदति, अस्तु, आदौ कः प्रश्नः कृतः आसीत्?
पाकः इत्यत्र धातुना साध्यभूता क्रिया उच्यते इत्यत्र किमपि मानं नास्ति, तर्हि मानं दर्शितं न वा? ओदनस्य पाकः इत्यत्र कर्मणि या षष्ठी सा एव मानम् अस्ति यत् ओदनस्य पाकः इत्यत्र साध्यभूता क्रिया विद्यते इति उत्तरं दत्तं न वा? दत्तम्। अधुना पुनः प्रश्नः अस्ति, अस्तु प्रकृत्या साध्यभूता क्रिया उच्यते इति अस्माभिः अङ्गीकृतं, प्रत्ययेन सिद्धभूता क्रिया उच्यते इत्यत्र किं प्रमाणम्? तर्हि अत्र अधुना तत् प्रमाणं दर्शयति। न च घयादिभिः सिद्धत्वेन अभिधाने मानाभावः, तर्हि मानाभावः नास्ति। कुतः? पाकः इत्युक्ते भवति, नष्टः इत्यादि आकांक्षा भवति न वा? आम भवति महोदय। तर्हि यदि क्रियान्तरस्य आकांक्षा भवति चेत् इदं सिद्धं यदत्र सिद्धभूता पदार्थः अस्ति, यतोहि सिद्धभूतं पदार्थं ज्ञात्वा एव क्रियायाः आकांक्षा भवति। ज्ञातम्? आम ज्ञातं महोदय। पाकः इत्युक्ते भवति नष्टो वा इत्याद्याकांक्षोत्थापनस्यैव मानत्वात्, धातुपस्थाप्यायां तद असंभवस्य उक्तत्वात्। धातुपस्थाप्यां क्रियां ज्ञात्वा क्रियान्तरस्य आकांक्षा न भवति इति अस्माभिः पूर्वमेव वर्णितं न वा? आम्। तस्मात् पाकः इत्यत्र तु क्रियां ज्ञात्वा क्रियान्तरस्य आकांक्षा जायते, तर्हि तेन इदं सूचितम् अत्र प्रत्ययः अपि क्रियायाः वाचकः अस्ति, स च क्रिया सिद्धभूता अस्ति, अत एव अत्र क्रियान्तरस्य आकांक्षा जायमाना अस्ति। ज्ञातम्? आम्। राहुलः? आं महोदय, ज्ञातम्। तस्मात् यदि क्रियान्तरस्य आकांक्षा भवति चेत् तत्र सिद्धपदार्थः अस्ति इति अवश्यम् अङ्गीकर्तव्यम्। ज्ञातम्? आम्। अतः अत्र उभयथा अपि क्रिया अस्ति। स्तोकः पाकः इत्यनापत्तेश्च यदि भवन्तः वदिष्यन्ति यद् अत्र प्रत्ययेन कापि क्रिया नोच्यते, तर्हि तथा न वक्तव्यम्। कुतः? स्तोकः पाकः इति प्रयोगः भवति न वा? भवति। यदि स्तोक पदार्थस्य धात्वर्थे अन्वयः क्रियते तदानीं तु स्तोकः पाकः इति न भविष्यति। तदा स्तोकमिति स्यात्। हाँ, किन्तु स्तोकः पाकः अयमपि प्रयोगः अस्ति, स्तोकं पाकः अयमपि प्रयोगः अस्ति। तस्मात् अत्र धात्वर्थः अपि विद्यते, प्रत्ययार्थोऽपि विद्यते। ज्ञातम्? आमाम्। अतः तर्हि प्रत्ययार्थः कीदृशः अस्ति? सिद्धभूतः अस्ति। धात्वर्थः कीदृशः अस्ति? तर्हि साध्यभूतः अस्ति। तस्मात् धात्वर्थान्वये स्तोकादि शब्देभ्यो द्वितीया, घयर्थान्वये प्रथमा पुल्लिंगता चेति तत्सिद्धये घयादेः शक्तिः उपेया। घयादेः उपेया। तस्मात् वैयाकरणैः अत्र वाचकद्वयम् अस्ति इति स्वीक्रियते। यतोहि स्तोकं पाकः अयमपि प्रयोगः साधुः, स्तोकः पाकः इति प्रयोगः अपि साधुः। तर्हि उभयोः साधुत्वं वक्तव्यम् अस्ति चेत् काचित् व्यवस्था कर्तव्या, तर्हि इयमेव व्यवस्था विद्यते। ज्ञातम्? एतेन नयादीनां प्रयोग साधुता मात्रमिति नैयायिक नव्योक्तम् अपास्तम्। नैयायिक नव्याः वदन्ति यत् घयादीनां घयादयः प्रत्ययाः ये सन्ति ते निरर्थकाः सन्ति, प्रयोग साधुता मात्र संपादनाय भवन्ति इति यैः उक्तं तेषां मतम् अपास्तम्। यदि तेषां मतं स्वीकुर्मः तर्हि स्तोकः पाकः इति प्रयोगः कथं स्यात्? न स्यात्। अतः घय प्रत्ययः अपि सार्थकः अस्ति। प्रयोग साधुता संपादनाय नैव आगतः, प्रयोग साधुता तो भवत्येव, सः सार्थकोऽपि विद्यते।
ज्ञातम्? न च घयन्त शक्ति उपस्थाप्यान्वये स्तोकः पाकः इति भवति इति वाच्यम्। अधुना एकः प्रश्नः अस्ति। पाकः इत्यत्र प्रकृति भागः अस्ति, प्रत्यय भागः अस्ति। राहुलः, आम् महोदय। तर्हि प्रकृतिः वाचिका पच्। अस्ति, प्रत्ययोपि वाचकः अस्ति। आम्। केचित् वदन्ति प्रत्ययः अत्र वाचकः नास्ति, प्रकृतिः वाचिका अस्ति, पुनः पाक इति घयन्त शब्दः अपि वाचकः अस्ति। घय प्रत्ययः वाचकः नास्ति। तस्मात् यदा पाक पदार्थः यः अस्ति तत्र यदा अन्वयः तदा स्तोकः पाकः इति प्रयोगः। यदा प्रकृत्यर्थे अन्वयः तदा स्तोकं पाकः इति प्रयोगः। नैयायिकाः एवं समाधानं कुर्वन्ति। ते किं वदन्ति? पाकः इत्यत्र घय प्रत्ययः वाचकः इति तैः नाङ्गीक्रियते। ते वदन्ति पाक इति घयन्तः वाचकः अस्ति, अथ च तद् घटकः यः प्रकृतिः अस्ति सा अपि वाचिका अस्ति। तत्र यदा प्रकृत्यर्थे अन्वयः तदा स्तोकं पाकः इति प्रयोगः। यदा पाक इति घयन्तस्य अर्थे अन्वयः तदा स्तोकः पाकः इति। तर्हि वैयाकरणाः वदन्ति एवं किमर्थम् अङ्गीकर्तव्यम्? यथा पश्यन्तु, पाचकः इत्यत्र धात्वर्थः अस्ति अथ च प्रत्ययार्थः अस्ति। तयोः अन्वयेन अर्थः आगच्छति न वा? आम्। यथा पचति इति समुदायः वाचकः इति केनापि उच्यते वा? न। पच वाचकः अस्ति, ति वाचकः अस्ति, अस्ति न वा? आम्। तथैव पाचकः इत्यत्रापि पच वाचकः अस्ति अथ च अक वाचकः अस्ति। पाचक इति वाचकः इति कथनस्य आवश्यकता नास्ति। तथैव पाकः इत्यत्रापि पच वाचकः अस्ति अथ च घय वाचकः अस्ति। समुदायः अपि वाचकः इति स्वीकरणस्य का आवश्यकता? समुदायः वाचकः इति उच्यते चेत् शक्यतावच्छेदकं शक्ततावच्छेदकं पाकत्वं स्यात्। शक्ततावच्छेदकं किं स्यात्? पाकत्वं स्यात्। तद् गुरुभूतम् अस्ति। अतः घय वाचकः अस्ति अथ च एकमेव भवति। एकमेव भवति, किन्तु घय प्रत्ययः वाचकः। तर्हि पाक इत्यत्र घय प्रत्ययः कस्मिन् रूपे विद्यते? अकार रूपः एव अस्ति न वा? तर्हि अत्र शक्ततावच्छेदकम् अत्वं भविष्यति अथवा घयत्वं वदतु। घयत्वं पाकत्वापेक्षया लघुभूतम् अस्ति न वा? अरे घयत्वम् इत्यत्र अल्पवर्णाः सन्ति अथवा पाकत्वम् इत्यत्र अल्पवर्णाः सन्ति? समानम्। कथं समानं? पा इत्यत्र दीर्घः अस्ति केवलं। तर्हि तावत् एक मात्रा भवति न वा? आम्। तदेव वदति। न च घयन्त शक्त्युपस्थाप्यान्वये स्तोकः पाकः इति भवति इति वाच्यं। तर्हि इति न वाच्यं। कुतः? घयन्तानुपूर्व्याः शक्ततावच्छेदकत्वे गौरवात्। पुनः वक्तुं शक्यते समानमेव अस्ति। तदा वदति अनुशासनमपि अस्ति न वा? भावे अर्थे घयः विधानं कृतम् अस्ति न वा? आम्, कृतमस्ति। तर्हि यदि अनुशासनं प्रत्ययस्य अर्थं वदति चेत् प्रत्ययस्य एव अर्थः स्वीकार्यः। तदन्तस्य अर्थः कुतः स्वीकार्यः? कारणं किम् अस्ति? अत्र वाचकद्वयं तु स्वीकर्तव्यमेव। स्वीकर्तव्यं न वा? आम्। स्तोकं पाकः स्तोकः पाकः इति द्वयोः प्रयोगयोः साधनाय
अत्र वाचकद्वयं स्वीकर्तव्यम्। आम् तर्हि पच अथ च घञ् इत्यनयोः वाचकत्वं वैयाकरणैः उच्यते। घञ् अपि वाचकः अस्ति, तत्र घञ् विधायकं सूत्रं प्रमाणम्। आम् नैयायिकाः वदन्ति अत्र घयन्तः वाचकः अस्ति, अथ च तद् घटकः यः प्रकृतिः अस्ति सा वाचिका अस्ति। तर्हि घयन्तः अपि वाचकः इत्यत्र किं मानम्? घयन्ते तु शक्तिबोधकं किमपि सूत्रं नास्ति, अतः अनुशासनमपि घय प्रत्ययस्यैव अर्थं वदति। तस्मात् घय प्रत्ययः वाचकः इति वक्तव्यम्। घय प्रत्ययः प्रयोग साधुता संपादनाय आगतः, अत्र घयन्तः वाचकः इति कथनस्य का आवश्यकता? किंच भाष्यम् अपि प्रमाणम् अस्ति। भाष्यकारः किं वदति? कृद अविहितः भावः द्रव्यवत् प्रकाशते इति भाष्यकारः वदति न वा? आम् आम् कृदन्त अविहितः भावः द्रव्यवत् प्रकाशते इति भाष्यकारेण उक्तं वा? नोक्तम्। तस्मात् कृतः कृत प्रत्ययस्यैव अर्थः तत्र अंगीकार्यः, न तु कृदन्तस्य। एवं च घञ् शक्त्यभिप्रायेण कृद अविहितः इति भाष्यम्, अतो न तद्विरोधः इति भावः। कृद अविहितः भावः द्रव्यवत् प्रकाशते इति भाष्यम् घञ् प्रत्ययस्य अर्थम् आदाय प्रोक्तम् अस्ति, अतः भाष्यस्यापि विरोधः न भवति। पुनः भट्टोजी दीक्षितेन कौण्डभट्टेन च यदुक्तं प्रकृत्या साध्यभूतायाः क्रियायाः प्रतीतिः भवति, तस्य कथनस्यापि असंगतिः न भवति। कुतः? यथा पश्य मृगो धावति इत्यत्र क्रियायाः वाचकद्वयम् अस्ति, तथैव पाकः इत्यत्रापि क्रियायाः वाचकद्वयम् अस्ति। ज्ञातम्? आम् ज्ञातम्। अधुना घयादीनां प्रयोग साधुता एव फलम् इति कुत्र उक्तम् अस्ति? तर्हि अयं विचारः व्युत्पत्तिवादे समागतः अस्ति। तस्य अंशः मया अत्र स्थापितः अस्ति, तत् किञ्चित् विचारयामः। तत्र व्युत्पत्तिवादे एवं प्रश्नः अस्ति, क्रिया विशेषणानां कर्मत्वं क्लीबत्वं एकत्वं च। श्रीवास महोदयः। आं महोदय शृणोमि। क्रिया विशेषणानां कर्मत्वं क्लीबत्वं एकत्वं च इति नैयायिकानां वचनम् अस्ति न वा? अस्ति महोदय। स्तोकं पाकः इत्यत्र वैयाकरणैः तु एवम् उच्यते, स्तोकस्यापि कर्म संज्ञा भवति, तस्मात् कर्मणि द्वितीया विद्यते। अतः क्रिया विशेषणानां कर्मत्वं क्लीबत्वं एकत्वं च इति यः सिद्धान्तः अस्ति, सः अपूर्व सिद्धान्तः नास्ति, अपितु कर्तुरीप्सिततमं कर्म इति सूत्रेण यदुक्तं तस्यैव अनुवादकम् इदं वचनम् इति वैयाकरणैः उच्यते। नैयायिकैस्तु इदं स्वतन्त्रं वचनम् अस्ति इति उच्यते। तेन स्तोकं पचति इत्यादौ स्तोक पदार्थस्य कर्म संज्ञा नैयायिकैः नोच्यते, अपितु क्रिया विशेषणानाम् इति वचनं विद्यते, अतः अत्र द्वितीया भवति इति नैयायिकाः वदन्ति। अवगतम्? आम् अवगतम्। तर्हि तत्रैव स्तोकं पचति इति विचारः अस्ति, तत्र इदं वचनम् आगतं। तदा तैः शंका कृता यत् यदि क्रिया विशेषणानां कर्मत्वं क्लीबत्वं एकत्वं च इति यदि नियमः अस्ति चेत्, स्तोकः पाकः इत्यत्र स्तोक पदार्थः क्रिया विशेषणम् अस्ति न वा? अस्ति महोदय। तर्हि अत्रापि द्वितीया स्यात्, आम्। क्लीबत्वं स्यात्, एकवचनं च स्यात्, स्तोकं पाकः इति प्रयोगः भवेत्, स्तोकः पाकः इति प्रयोगः न भवेत् इति प्रश्नः आगतः। न चैवम् इत्युक्ते
क्रिया विशेषणानां कर्मत्वं क्लीबत्वं एकत्वं च इति यदा स्वीक्रियते तदा स्तोकः पाकः इत्यादौ अपि द्वितीया प्रसंगः। तत्रापि स्तोकादेः क्रियायाम् एव विशेषणत्वात् भावकृतां प्रयोग साधुत्व मात्रार्थकतया अत्र उक्तम् अस्ति भावकृत प्रत्ययाः ये सन्ति ते प्रयोग साधुत्व संपादनाय आगताः सन्ति। अतः धातुनैव तत्र पाकादि प्रतिपादनात् अत्र वाचकः धातुः एव अस्ति। अतः स्तोकं पचति इत्यत्र यथा धात्वर्थे स्तोक पदार्थः विशेषणं तथैव स्तोकः पाकः इत्यत्रापि स्तोक पदार्थः धात्वर्थे एव विशेषणम् अस्ति। घयर्थे विशेषणं नास्ति। कुतः? घयः अर्थः एव न भवति। तस्मात् अत्र द्वितीया स्यात् इति प्रश्नः कृतः। भावकृतां प्रयोग साधुत्व मात्रार्थकतया धातुनैव तत्र पाकादि प्रतिपादनात् इति वाच्यं तर्हि तैः उक्तं न वाच्यम्। एवं संदेहः न कर्तव्यः। कुतः? पश्यन्तु किम् उत्तरं दत्तं। क्रियापदस्य तत्र सार्थक प्रत्ययान्त धातु उपस्थाप्य अर्थपरत्वात्। राहुलः। आं महोदय। क्रिया विशेषणानां कर्मत्वं क्लीबत्वं एकत्वं च इति नियमः अस्ति। आम्। ज्ञातम्? आम्। अत्र क्रियापदं किं परम् अस्ति तर्हि तैः उक्तं क्रियापदेन तत्र सार्थक प्रत्ययान्त धातु उपस्थाप्य अर्थस्य ग्रहणं कर्तव्यम्। यत्र सार्थक प्रत्ययान्तः धातुः अस्ति यत्र सार्थक प्रत्ययान्त धातुरस्ति तदुपस्थाप्ये अर्थे यदा अन्वयः तदा एव अयं नियमः प्रवर्तते। एवं यथा नाम पचति इत्यत्र। स्तोकं पचति इत्यत्र तिप् प्रत्ययः सार्थकः अस्ति न वा? आमां अतः तत्र सार्थक प्रत्ययान्तः धातुः अस्ति पच धातुः। तेन यः अर्थः प्रतिभाति तस्मिन् यदि किमपि विशेषणम् अस्ति चेत् क्रिया विशेषणानाम् इति न्यायस्य प्रवृत्तिः भविष्यति। स्तोकः पाकः इत्यत्र तु निरर्थक प्रत्ययान्तः धातुः अस्ति। किमस्ति? निरर्थक प्रत्ययान्त धातुरस्ति। यतोहि तैः घयः निरर्थकत्वम् अङ्गीक्रियते। तस्मात् अत्र निरर्थक प्रत्ययान्तः धातुः अस्ति। अतः तदुपस्थाप्ये अर्थे यदि किमपि विशेषणं भवति चेत् क्रिया विशेषणानाम् इति न्यायस्य प्रवृत्तिः नैव भवति। नाम क्रिया विशेषणानाम् इति नियमस्य संकोचः क्रियते। संकोचः कृतः। ज्ञातम्? तस्मात् एवं समाधानं कृतं। तर्हि अनेन समाधानेन इदं सूचितं न वा यत् भावकृतां निरर्थकत्वम् अस्ति, प्रयोग साधुत्व मात्रार्थकत्वम् अस्ति इति सूचितं न वा? भावे ये प्रत्ययः भवन्ति ते सर्वेपि निरर्थकाः इति वा? अधुना पश्यतु, अधुना तु इदमेव आगतं न वा? आमामाम्। अग्रे गच्छन्तु चेत् सिद्धान्तः आगमिष्यति। इदं प्राथमिकम् उत्तरम् अस्ति। अस्तु। स्तोकं स्थीयते इति प्रयोगः भवति। अत्र यद्यपि भावे एव प्रत्ययः अस्ति किन्तु अस्य वर्तमानकालः अपि अर्थः अस्ति न वा ते इत्यस्य? आमस्ति महोदय। यतोहि यदा भावे तिङ् प्रत्ययाः भवन्ति चेत् तत्र संख्यायाः प्रतीतिः न भवति किन्तु कालस्य प्रतीतिस्तु भवत्येव। भवति न वा? आं महोदय भवति। अतः स्थीयते इत्यत्रापि भावे एव प्रत्ययः अस्ति किन्तु अयं निरर्थकः नास्ति, अयं तु सार्थकः अस्ति। अतः अत्र स्तोकं स्थीयते इति प्रयोगः भविष्यति। किन्तु स्तोकः पाकः इत्यत्र यः भावे प्रत्ययः अस्ति स तु सर्वथा निरर्थकः अस्ति। अतः अत्र स्तोकः पाकः इति प्रयोगः, अत्र च स्तोकं स्थीयते इति प्रयोगः।
निरर्थकत्वं कथम् उच्यते? यदि घञ् प्रत्ययः न स्यात् तर्हि तत्र प्रातिपदिकसंज्ञा न स्यात्, उत्पत्तिः न ओ स्यात्। प्रातिपदिक संज्ञा धात्वर्थम आदाय तत्र अस्ति, घयः कोऽपि अर्थः नास्ति। ज्ञातम्? धात्वर्थमादाय प्रातिपदिकसंज्ञा पश्यतु, कृदन्तत्वात् पाकः भवान् किं प्रातिपदिकसंज्ञा। शृणोतु राहुलः, पाकः इत्यत्र घञ् प्रत्ययस्य कोऽपि अर्थः नास्ति। अधुना कः प्रश्नः भवतां, वदतु। तत्र यदि घञ् प्रत्ययस्य अर्थः न स्यात् तर्हि कृदन्तत्वम् आश्रित्य प्रातिपदिकसंज्ञा न स्यात्। पश्यतु, कृदन्तत्वं तु अस्ति न वा अस्य? पाक इत्यस्य, शृणोतु, आदौ भवतां सम्पूर्णमपि उत्तरं दीयते, शृण्वन्तु। पाक इत्यस्य कृदन्तत्वम् अस्ति न वा? अस्ति। अस्ति। अत्र कश्चित् अर्थः अपि प्रतिभाति न वा? प्रतिभाति। प्रकृत्या एव प्रतिभाति, किन्तु अर्थः तु अस्ति न वा? न, मम मनसि प्रश्नः अस्ति, यदि निरर्थकः प्रत्ययः स्यात् तर्हि तस्मिन् प्रत्यये विना अपि अर्थक सर्वं कार्यं सिद्ध्यति खलु? अवश्यं सिद्ध्यति। तर्हि स्तोकः पक् इति प्रयोगः करिष्यति वा? नाम यदि प्रत्ययः न स्यात् तर्हि तस्य धातु नाम प्रातिपदिकसंज्ञा न स्यात्, तदन्तत्वात् समासदुष्टं अत एव किम् उक्तं, प्रयोग साधुता मात्रं फलम् अस्ति, अर्थः नास्ति। एवम्, अस्तु। तर्हि शब्दस्य उपरि पचति इत्यत्र सप्रत्ययः भवति, तस्य कः अर्थः? अर्थः कोऽपि नास्ति, किन्तु तं विना पचति इति प्रयोगः भवितुं नार्हति। अतः एतेषां प्रयोग साधुता संपादनम् एव फलम् अस्ति, वाच्यः कोऽपि अर्थः नास्ति इति नैयायिकानाम् अभिप्रायः। ज्ञातम्? ज्ञातम्। स्तोकं स्थीयते इत्यादौ आख्यातस्यापि वर्तमानत्वार्थकतया सार्थकत्वात्। अत्रापि सार्थकत्वम् अस्ति, अतः अत्र द्वितीया भवति, किन्तु अत्र प्रत्ययस्य सार्थकत्वं नास्ति, अतः अत्र द्वितीया न भवति। वैयाकरणानां न तर्हि स्तोकः स्थीयते इति भवति वा? वैयाकरणानां मते तु स्तोकं स्थीयते इत्येव भवति भोः। वैयाकरणानां स्तोकः स्थीयते इति भवति वा? न भवति। वैयाकरणानाम् अत्र प्रयोगद्वयं, स्तोकं पाकः, स्तोकः पाकः। अत्र तु एकः एव प्रयोगः, स्तोकं स्थीयते। ज्ञातम्? यतोहि अत्र इदं कर्तरि, अयं कर्तरि प्रयोगः नास्ति, भावे प्रयोगः अस्ति। तस्मात् अत्र स्तोकः स्थीयते इति तु नैव वक्तुं शक्यते। स्तोकं स्थीयते अस्ति चेत् इदं क्रियाविशेषणम् एव। ज्ञातम्? अतः द्वितीया एव भविष्यति, अत्र प्रथमा कथमपि भवितुं नार्हति। नहीं समझ में आया? हाँ गुरुजी, ठीक है। न च वर्तमानत्वाद्यविवक्षायां द्वितीयानुपपत्तिरिति वाच्यं। तर्हि केनचिदुक्तमस्तु स्तोकं स्थीयते इत्यत्र यदा वर्तमानत्वम् अस्ति तदा द्वितीया भविष्यति इति स्वीकृतम्, किन्तु यदि वर्तमानत्वादिकम् अविवक्षितम् अस्ति तदा कः प्रयोगः? तदा द्वितीया न स्यात्। तर्हि इदम् उत्तरम् अस्ति, विवक्षा वा भवेत् अविवक्षा वा भवेत्, तस्य प्रत्ययस्य अर्थः तु कालः अस्ति अवश्यम्। अधुना तस्य अविवक्षा कृता इति वक्तुः इच्छा अस्ति, किन्तु प्रत्ययः तु निरर्थकः नास्ति। अतः स्तोकं स्थीयते इत्यत्र तु द्वितीया अवश्यं भविष्यति। यथा वर्तमानत्वादि विवक्षा स्थल इव अर्थबोध प्रयोजक आकांक्षा सालित्वेनैव तद विवक्षा स्थलेपि भाव प्रत्ययस्य अर्थवत्वात्। अर्थ प्रयोजक आकांक्षा तो विद्यते, तस्य प्रतीतिः भवति न वा इति भिन्ना कथा। तस्मात् स्तोकं स्थीयते इत्यत्र यथा विवक्षा स्थले ते प्रत्ययः सार्थकः अस्ति, तथैव अविवक्षा स्थले अपि ते प्रत्ययः सार्थकः एव अस्ति। बोधे तस्य अर्थस्य प्रतीतिः भवति न वा इति भिन्ना कथा। तस्मात् स्तोकं स्थीयते इत्यत्र अवश्यं द्वितीया भवति,
तत्र समस्या नास्ति। तर्हि ज्ञातं नव्य नैयायिकैः कुत्र उक्तम् अस्ति? श्रीवास महोदयः। आम् महोदय ज्ञातम्। तर्हि अधुना प्रश्नः भवति, शृण्वन्तु, यत् किं नैयायिकानां मते स्तोकं पाकः इति प्रयोगः न भविष्यति वा? तदपि भविष्यति। तदपि भविष्यति, किन्तु अधुना यद् उत्तरं तैः दत्तं तदनुसारं तु न स्यात्। अतः पुनः अग्रे वदति अन्येषां मतं। घयन्तस्यापि इति भूषणसारे उक्तं न वा? इदं घयन्तशक्त्युपस्थाप्यान्वये स्तोकः पाकः इति तन्मतम् अधुना वदति। पश्यन्तु, केचित्तु धातोः इव घयन्तस्यापि पाकादौ शक्तिः उपेयते। केचित् इदं वदन्ति पाकः इत्यत्र धातोः अपि अर्थः अस्ति, घयन्तस्यापि अर्थः अस्ति। धातोः अपि अर्थः अस्ति, घय प्रत्ययस्यापि अर्थः अस्ति। घय प्रत्ययस्य न वो घयन्तस्यापि अर्थः अस्ति। घयन्तस्य। तस्मात् धात्वर्थे यदा अन्वयः तदा स्तोकं पाकः इति, गयन्ते यदा अन्वयः तदा स्तोकः पाकः। स्तोकः पाकः इति। एवं अवश्यं स्वीकर्तव्यम्, अन्यथा नैयायिकानां मते स्तोकं पाकः इति प्रयोगस्य विलोपापत्तिः स्यात्। तस्मात् तैः एवम् उक्तम्। अत्र वाचकद्वयम् अस्ति, धातुः तदन्तश्च। ज्ञातम्? केचित्तु धातोः इव घयन्तस्यापि पाकादौ शक्तिः उपेयते। केचित् नैयायिकाः घयन्तस्यापि वाचकत्वं स्वीकुर्वन्ति, अथ च धातोः वाचकत्वं तु स्वीकुर्वन्त्येव। तत्र यदा धात्वर्थे अन्वयः तदा कः प्रयोगः? स्तोकं पाकः। यदा घयन्तार्थे अन्वयः तदा स्तोकः पाकः प्रयोगः भवति। ज्ञातम्? आम् ज्ञातम्। केचित्तु धातो इव घयन्तस्यापि पाकादौ शक्तिः उपेयते। अधुना प्रश्नः अस्ति, घयन्तस्य शक्तिः कुतः अङ्गीक्रियते? प्रत्ययस्यैव शक्तिं स्वीकुर्वन्तु। घयन्तस्य शक्तिः कुतः? तर्हि ते वदन्ति एका समस्या अस्ति, तस्याः निवारणाय घयन्तस्य शक्तिः अवश्यं स्वीकर्तव्या। का समस्या अस्ति? तर्हि एकः न्यायः अस्ति, प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम् इति व्युत्पत्तिः प्रसिद्धा अस्ति न वा श्रीवास महोदयः? महोदय इमं न्यायमहं न जानामि। तर्हि अयम् एकः न्यायः अस्ति, प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम्। अयम् अभिप्रायः प्रत्ययानां स्वप्रकृत्यर्थे एव अन्वयः भवति। प्रत्ययार्थस्य स्वप्रकृत्यर्थे एव अन्वयः भवति। इदं तु प्रसिद्धम् अस्ति न वा? प्रत्ययार्थस्य प्रकृत्यर्थे अन्वयः भवति, प्रकृत्यर्थस्य प्रत्ययार्थे अन्वयः भवति। आम् आम् महोदय। तस्मात् पुनः प्रकृतिः का? तदा नैयायिकानां मते प्रकृतेः लक्षणम् अस्ति प्रत्ययात् अव्यवहित पूर्ववर्तित्वं यस्य अस्ति तस्यैव प्रकृतित्वम्। तर्हि पश्यन्तु, पाकः इत्यत्र सुप्रत्ययात् अव्यवहित पूर्वं किम् अस्ति? पाक इति। पाक इति। तस्मात् सुप्रत्ययस्य प्रकृतिः पाक इति अस्ति न वा? अस्ति महोदय। अतः सुप्रत्ययार्थ संख्यायाः पाक पदार्थे एव अन्वयः भविष्यति। तस्य एकदेशे प्रकृत्यर्थे अन्वयः न भविष्यति। सुप्रत्ययस्य अर्थः संख्या विद्यते न वा?
आम् विद्यते संख्या कारकं हाँ कारकादि। पाकः पाकौ पाकः पाकं पाकौ पाकान् इत्यादौ सु विभक्तीनाम् अर्थः संख्या अस्ति। सूप् स्वादि प्रत्ययानां प्रकृतिः घयन्ता एव अस्ति न वा? आं महोदय। तस्मात् घयन्तस्य अर्थे एव विभक्त्यर्थस्य अन्वयः भविष्यति। आं महोदय। तत्र पच धात्वर्थे विभक्त्यर्थस्य अन्वयः न भविष्यति। तस्मात् घयन्तस्य शक्तिः स्वीकर्तव्या इति तेषां मनसि एवं विचारः आगतः। तस्मात् ते घयन्तस्य शक्तिं स्वीकुर्वन्ति। घयन्तस्य पाकादौ शक्तिः कुतः अंगीक्रियते तर्हि तत्र तेषाम् इयमेव समस्या अस्ति। अतः घयन्तस्य शक्तिं स्वीकुर्वन्ति। केचित्तु धातोः इव घयन्तस्यापि पाकादौ शक्तिः उपेयते। अन्यथा सुविभक्त्यर्थ संख्या कर्मत्वादीनां तत्र पाकादौ अन्वयानुपपत्तेः। प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम् इति व्युत्पत्तेः। धातूनां च सुविभक्ति अप्रकृतित्वात् इति। तर्हि एवं कश्चित् विचारः व्युत्पत्तिवादे अस्ति। अत्र प्रसंगः आसीत् तस्मात् मया प्रोक्तम्। अतः हाँ उच्यतां महोदय, भानुप्रकाश महोदय, कः संशयः अयं न ज्ञातः मया। संदेहः नैयायिकानां मते प्रकृतिः एकं पदम् इति भवेत्। प्रत्ययः एकं पदं खलु। सत्यं, यतोहि पदस्य लक्षणं तेषां मते अस्ति शक्तं पदम् इति। शक्तं पदम्। तस्मात् प्रकृतिः अपि पदम् अस्ति, प्रत्ययोपि पदम् अस्ति इति वक्तुं शक्यते। तत्र समस्या नास्ति। अतः किन्तु प्रकृति प्रत्यय इति विभागः अपि विद्यते न वा? तस्मात् अत्र पाकः इत्यत्र सु अपि पदम् अस्ति, पाक इत्यपि पदम् अस्ति, किन्तु सुप्रत्ययस्य प्रकृतिः अपि पाक इति घयन्तः शब्दः अस्ति। अतः सुप्रत्ययस्य अर्थः या संख्या अस्ति तस्याः अन्वयः घयन्तार्थे एव भविष्यति। तस्मात् घयन्तस्य अर्थः कश्चित् अवश्यं स्वीकर्तव्यः इति धिया ते नैयायिकाः घयन्तस्यापि पाकादौ शक्तिं स्वीकुर्वन्ति। धन्यवादः महोदय। हाँ हाँ अन्यः इतोपि सन्देहः अस्ति महोदय, लिखामि। एवम् अस्ति। अहं भवतां समेषां कृते स्वकीयां वाट्सप् संख्यां दास्यामः, मेल् करिष्यामः। तत्र भवन्तः परम् अपि प्रश्नान् लेखितुं शक्नुवन्ति। तदा तदा तेषां समाधानं वयं करिष्यामः। अधुना कश्चित् सन्देहः अस्ति चेत् उच्यताम्। मीमांसकानां मते हाँ भावना द्वयो अस्ति खलु, आदि भावना शाब्दी भावना इति। सत्यं सत्यं। व्याकरणानां मते तथा अत्र तु आचार्यः तथा विचारः नास्ति। अत्र तु व्यापारः अस्ति तावदेव। तत्र शाब्दी भावना अर्थी भावना एवं विभागः वैयाकरणैः न कल्पितः। अस्तु महोदय। हाँ महोदय, हाँ हाँ उच्यताम्। केचित् तु उपेयते उपेयते इति यत् रूपम् उपपूर्वक ई धातो रूपम् अस्ति। पश्यन्तु, उप इण धातोः उपेयते शक्तिरुपेयते। शक्तिः उपेयते। अत्र उपसर्गः अस्ति। पुनः
कः धातुः? ई धातु तो उपेति उपेति इति परस्मैपदं अत्र भवति। तु कर्मणि प्रयोगः अस्ति, आत्मनेपदं। कर्मणि प्रयोगः अस्ति, तस्मात् ओ केचित् केचित् तु इति प्रथम पश्यन्तु आचार्यः, सत्यं, केचित् तु उपेयते। तर्हि अत्र कः धातुः उच्यते भवद्भिः? ई धातु उपपूर्वक ई ई धातु धातु। अस्ति, धातु। इण धातुः, इण धातु अङ्गीक्रियते आमाम्। चेत् किं रूपं भविष्यति तत्र तु? यथा एति यीत हाँ। यन्ति इति रूपं न भवति वा? तर्हि अत्र आत्मनेपदं कथम्? अहं तदेव वचामि। ओ, कस्यचित् समीपे उत्तरम् अस्ति वा? अधुना मम मनसि उत्तरं नास्ति। अहं मन्ये कर्मणि एव कर्मवाच्ये एव आगतौ भवति। चेत् अयन्ति स्यात्, परन्तु अरे उपेयते एकारः कुतः आगतः? पूर्वं केचित् अस्ति तथा परं कर्मवाच्यं किमर्थं हाँ, भविष्यति? सत्यं, कर्मवाच्यं तु नास्ति, कर्तरि एव प्रयोगः। पश्यामि अशुद्धं लिखितं वा? अशुद्धं नास्ति, किमपि सूत्रम् अवश्यं स्यात्, अहं न स्मरामि, परं वक्तुं शक्नोमि महोदय। अस्तु अस्तु महोदय, अस्तु। उपेयते। आर सुरेश महोदयाः के सन्ति? तर्हि एवं मया विचारः प्रोक्तः अस्ति। श्वः तु पाठः अग्रे न गमिष्यति, किन्तु अस्माभिः परम् अपि किञ्चित् क्रियते इति कल्पितम् अस्ति चेत् इदं प्रकरणं वयं समापयामः। अद्य अत्रैव विरम्यते मया। ओम शांति शांति शांति। हरि ओम तत्सत्। श्री राम कृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।